बलम पजामि देवदाम्बुजम् अकामिना सदामदम् निकाम श्याम सुन्दरम् भवाम्बुनाथमन्दरम् प्रफुल्लकञ्जलोचनम् मदादिदोषमोचनम् प्रलम्बबाहुविक्रमम् प्रभो प्रमेयवैभवम् निसङ्गचापसायकम् धरम् त्रिलोकनायकम् दिनेशवंशमण्डनम् महेशचापखण्डनम् मुनीन्द्रसन्तरञ्जनम् सुधारिवृन्दवञ्जनम् मनोजवेरिवन्दितम् अजादिदेवसेवितम् विशुद्धबोधविग्रहम् समस्तदुःखमातुषणामहं नमामि निरापतिं सुखाकरीं च तां गतिं भजे सदग्निसानुजं सीप्रतिप्रियानुजं वदन्विमूलये नरा भजन्ति हीनमत्सरा पतन्ति नो भवार्णवे वितर्कवीचिसङ्कुले विवेकवासिनः सदा भजन्ति मुक्तये मुदा निरस्य इन्द्रियादिकं प्रयान्ति ते स्वगतिं स्वकं तमेकमद्भुतं प्रभुं निरीहमीश्वरं विभुं जगद्गुरुं च शाश्वतं पुरीयमेव केवलं भजामि भावपल्लवं कुयोगिनां सुदुर्लभम् स्वभक्तकल्पपादपं समं सुसेव्यमनुपहम् अनूपरूपभूपतिं नतोऽहमूर्विजापतिं प्रसीद मे नमामि ते पदाब्जभक्ति देहि मे पठन्ति ये स्तवं विदं नरादरेण ते पदं व्रजन्ति नात्र संशयं त्वदीयवाक्तिसंयुक्ताः ॐ नमः शिवाय ॐ नमः शिवाय हर हर भोले नमः काशिका पुरादिनाथ काल भैरवं भजे
धर्म मार्गनाशकम् धर्म पासमोचकम् सुधर्मदायकम् स्वर्ण वर्ण शेष पास शोभितांग मंडलम् आशिका पुरादिनाथ काल भैरवम् मगे श्री आशिका पुरादिनाथ काल भैरवम् मगे श्री आशिका